वयं भगं मित्रमादितिं दक्षमश्रितम् अर्जमणं वारुणगुं स्वधीनः सुभगामयत्करत् नो वादो मयो भुवादो एकजन्तन्नमादा पृथ्वी तद्विदा द्यौः तद्ग्रावाणः सोमसुतो मयो भुवतो तस्मिना शृणुदन् दृश्याशुभं माधमीदानं जगतसुगस्पतिन्देयञ्जिन्वमवसे उमहे वयं भूघानो यथा वेदसामशद्विधे रक्षिता पायुर्दब्धा स्वस्ताये स्वस्ति न इन्द्रोर्धस्रवाः स्वस्ति नः भूगा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रगतस्वामरुदः वृष्णिमातिरः शुभं जावानो विदधे कुजगमयः अग्नेजुहामनिवः सूररिक्षसो स्वेनो देवा अभिषागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षाभिचित्राः स्तरैरङ्गैस्तुवाकुंसस्तनो वृव्यसे महि देवहितं जदायुः सतमिन्नो सरदो अन्ति देवाजत्राणचक्राजरसन्दनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीर्गदायुर्गन्तो आदितिर्यौरादितिरन्तरिक्षमादितिर् माता शपिता शपुत्रः विश्वे देवादितिः पञ्चजन आदित्रजातम् शान्तिरन्तरिक्षगुं शान्तिः शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधेजतो यदा समीहसे ततो नो अभयन् गुरु शन्नः गुरुप्रजाभ्यो वयन्नः वसुभ्यः ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः भूगा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु दधातु प्रकृतस्वामरुदः वृष्णिमातिरः शुभं जावानो विदधे कुजगमयाग्नेजुवामनिवः सूरजगसो विश्वेनो देवाभिषागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षाभिचित्राः स्तरैरङ्गैस्तुवाकुंसस्तनो वृव्यसे महि देवहितं जदायुः सतमिन्नु सरदो अन्ति देवाजत्राणचक्राजरसन्दनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीर्गदायुर्गन्तो ऐद्यौरादितिरन्तरिक्षमायतिं माता सपिता सपुत्रः विश्वे देवादितिः पंचजनाद्यात्म देवौ शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्ति वनस्पतयः शान्तिर्विश्वे देवाः शान्तिं शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधेजतो यथा समीहतो नो वयन् कुरुषन्नः गुरुप्रजाभ्यो वयन्नः वसुभ्यः ओम नमो गणेभ्यो गणपतिभ्यो नमो नमो व्रातेभ्यो व्रातृभ्यो नमो नमो वृत्तेभ्यो वृत्तिभ्यो नमो नमो विरूपेभ्यो स्वरूपेभ्यो नमो नमः गायत्री शुचिभिः सम्यन्त्वा ओम श्री शंकर शिवाय प्रियता नाम बोले शंकर भगवान की जय। तदुपरान्ते मध्ये वामस्ते नक्षतान् गृहीत्वा दक्षिणेन्द्र परिप्रेक्ष्य ओम लक्ष्मीनारायणाभ्यां नमः वामहेश्वराभ्यां नमः वाणीनगरवाभ्यां नमः सजीवनन्दाभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः वास्तुदेवताभ्यो नमः स्थान देवताभ्यो नमः प्रधान देवताभ्यो नमः कुलदेव्यो नमः कुलदेवताभ्यो नमः मातृचन्द्रभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः वास्तुदेवताभ्यो नमः भूतेश्वराय नमः अचलेश्वराय नमः रंगेश्वराय नमः गंगेश्वराय नमः शगण शिवाय नमो नमः श्री बुद्धिसहित महागणाधिपतये नमः बोले शंकर भगवान की जय। हाथ जोड़कर प्रार्थना करिए सो कही जय गंता जय कपलो गंगा लंबूद्र शिवगणो विघ्ना सुनायका तुमर के दुगना देखो वालचंद्र जय गंजाना द्वार सीता नामानि या बड़े जणु या विदपि विद्यारंभे वाय च प्रवेशे निर्गमनता संग्रामे संकटै जय वा विघ्नदसन जायते शुक्लां भद्रं देवं सजीवनं चतुर्भुजं प्रसन्नवदनं